Hare Krishna, everyone. So, we are learning Srimad Bhagavatam, important verses. We are in the 11th canto. Today, we will learn from 11.5.36. Let us first learn word by word. Mataji, you have to show नीचे के भाग. थोड़ा नीचे करूं? हाँ, word पहला पढ़ना है ना. हाँ सॉरी You forgot. या नो Kalim कलिं Sabhajayanti सभाजयन्ति आर्याः आर्याः गुणज्ञः गुणज्ञः सारभागिनः सारभागिनः यत्र यत्र संकीर्तन एव सर्व स्व अर्थः अभिलभ्यते. Let us see the meaning. Those who are actually advanced in knowledge are able to appreciate the essential value of this age of Kali. Such enlightened persons worship Kali Yuga because in this fallen age, all perfection of life can easily be achieved by the performance of Sankirtan. Let us learn the shloka line by line. Kalim sabhajayantyaryaha. कलिं Whichever lines are tough, I will repeat twice. Okay. Kalim sabhajayantyaryaha. Gunagnya sarabhaginaha. Yatra sankirtanenaiva सर्वस्वार्थोभिलभ्यते. सर्वस्वार्थोभिलभ्यते. दो लाइन. कलिं सभाजयन्त्यार्याः गुणज्ञा सारभागिनः. यत्र संकीर्तनेनैव सर्वस्वार्थोभिलभ्यते. पूरा श्लोक. कलिं सभाजयन्त्यार्याः गुणज्ञा सारभागिनः यत्र संकीर्तनेनैव सर्वस्वार्थोभिलभ्यते. कलिं Yes, this shloka is in normal Bhagavad Gita tune, Anushtup Chandas. Let us learn that. Kalim sabhajayantyaryaha कलिं सभाजयन्त्यार्याः
कलिं सभाजयन्त्यार्याः कलिं गुणज्ञासारभागिनः गुणज्ञासारभागिनः यत्र संकीर्तनेनैव यत्र संकीर्तनेनैव सर्वस्वार्थोऽभिलभ्यते सर्वस्वार्थोऽभिलभ्यते दो लाइन टुगेदर कलिं सभाजयन्त्यार्याः गुणज्ञासारभागिनः कलिं सभाजयन्त्यार्याः गुणज्ञासारभागिनः यत्र संकीर्तनेनैव सर्वस्वार्थोऽभिलभ्यते यत्र संकीर्तनेनैव सर्वस्वार्थोऽभिलभ्यते पूरा श्लोक कलिं सभाजयन्त्यार्याः गुणज्ञासारभागिनः यत्र संकीर्तनेनैव सर्वस्वार्थोऽभिलभ्यते One more time. Kalim sabhajayantyaryaha gunajñasara bhaginaha yatra sankirtane naiva sarvasvarto bhilabhyate. कलिं सारभागिनः नैव सर्वस्वार्थोऽभिलभ्यते. Verse 11.5.41. Let us learn that. Devarishi Bhuta Apta Nranam Pitrunam Na Kinkaraha Na Ayam Rinicha Rajan Sarva Atmana Yaha Charanam Charanyam
ततः ततः मुकुन्दं मुकुन्दं परिहृत्य परिहृत्य कर्तं. Let us see the translation. O king, one who has given up all material duties and has taken full shelter of the lotus feet of Mukunda, who offers shelter to all, is not indebted to the demigods, great sages, ordinary living beings, relatives, friends, mankind, or even one's forefathers who have passed away, since all such classes of living entities are part and parcel of the Supreme Lord. One who has surrendered to the Lord's service has no need to serve such persons separately. Let us learn this line by line. देवर्षि भूताप्त नृणाम पितृणाम देवर्षि भूताप्त नृणाम पितृणाम न किंकरो नायम ऋणी च राजन राजन् सर्वात्मना यः शरणं शरण्यं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् गतो मुकुन्दं परिहृत्यकर्तम् दो लाइन एक साथ देवर्षि भूताप्त नृणाम पितृणाम न किंकरो नायम ऋणी च राजन देवर्षि राजन् सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् Request all of you to be attentive. You start only after I complete. I already say 1 line, 2 line, 4 line. So be attentive. Now, two lines, one more time I am taking. देवर्षि भूताप्त नृणाम पितृणाम न किंकरो नायम ऋणी च राजन देवर्षि राजन् सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् पूरा श्लोक देवर्षि भूताप्त नृणाम पितॄणाम न किंकरो नायम ऋणी च राजन सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् देवर्षि is set to Trishtup Chandas, so tune accordingly. I will say, repeat.
देवर्षि भूताप्तनृणां पितॄणां देवर्षि भूताप्तनृणां पितॄणां देवर्षि भूतानां पितॄणां न किङ्करो नायं ऋणी च राजन् न किङ्करो नायं न किङ्करो नायं ऋणी च राजन् न किङ्करो नायं सर्वात्मना यः शरणं शरण्यम् सर्वात्मनाय शरणं सर्वात्मना यः शरणं शरण्यम् सर्वात्मनाय शरणं गतो मुकुन्दं परिहृत्य कर्तम् गतो मुकुन्दं परिहृत्य कर्तम् गतो मुकुन्दं दो लाइन देवर्षि भूताप्तनृणां पितॄणां न किङ्करो नायं ऋणी च राजन् देवर्षि देवर्षि भूताप्तनृणां पितॄणां न किङ्करो नायं ऋणी च राजन् देवर्षि सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् पूरा श्लोक देवर्षि भूताप्तनृणां पितॄणां न किङ्करो नायं ऋणी च राजन् सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् One more time. देवर्षि भूताप्तनृणां पितॄणां न किङ्करो नायं ऋणी च राजन् सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम् आज सीखा हुआ श्लोक दोनों रिवाइज होगा। इलेवन 11.5.36 कलिं सभाजयन्त्यार्याः गुणज्ञासारभागिनः यत्र संकीर्तनेनैव
लभ्यते। 11.5.41 देवर्षि भूताप्तनृणां पितॄणां न किङ्करो नायं ऋणी च राजन् सर्वात्मना यः शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तम्। रिपीट आफ्टर मी। हरे कृष्णा कृष्णा हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे कृष्ण कृष्ण हरे राम हरे राम हरे राम हरे राम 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 हरे हरे राम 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 हरे